यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमा लोकान् न हन्ति न निबध्यते यस्य न अहङ्कृतः भावः बुद्धिः यस्य न लिप्यते हत्वा अपि सह इमान लोकान न अंति न निबध्यते यस्य नाहंकृतो भावो यस्य नाहंकृतो भावो बुद्धिर्यस्य न लिप्यते बुद्धिर्यस्य न लिप्यते पि स इमान् लोकान् हत्वापि स इमान् लोकान् इमान लो नहन्ति न निबध्यते नहन्ति न निबध्यते यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते यस्य नाहङ्कृतो भाव न लिप्यते हत्वापि सैमाम् लोकान् न हन्ति न निबध्यते